आपकी किस्मत की चमक शत्रु को राख बना देगी, क्योंकि सूर्य देव के इस चमत्कारी मंत्र के प्रभाव से भाग्य का उदय होना तय माना गया है। भक्तों, जिस प्रकार नित्य दिन सूर्य का उदय होता है, ठीक उसी प्रकार आपका भाग्य उदय होगा और आपके शत्रुओं के भाग्य का अस्त होना प्रारंभ हो जाएगा। भक्तों, जलन, ईर्ष्या, द्वेष जैसी कुविचारों को अपने अंदर पालने वाला आपका दुष्ट शत्रु कुविचारों की अग्नि में जलकर राख हो जाएगा। भक्तों, शास्त्रों के अनुसार जो भी भक्त भगवान सूर्यदेव के इस दिव्य मंत्र का जाप करते हैं या मंत्र उच्चारण पाठ को श्रवण करते हैं, सूर्यदेव उनके जीवन को ज्ञान रूपी प्रकाश से रोशन कर देते हैं। दिमाग में चल रहे हलचल को शांत करके शत्रुओं को नाश एवं शत्रुओं पर विजय प्राप्त करने की शक्ति सूर्यदेव शीघ्र प्रदान करते हैं। सूर्यदेव का ये दिव्य मंत्र राज सत्ता हासिल करने की शक्ति भी प्रदान करेगी। भक्तों, माने तो ये मंत्र किस्मत को एक नई चमक प्रदान करेगी और उस चमक को देखकर आपके शत्रुओं का ईर्ष्या, द्वेष, जलन एक दिन उसे राख बना देगी। भक्तों, सिर्फ आप सूर्यदेव का ध्यान करते हुए अपने जीवन से शत्रुओं को दूर रखने और सभी सुखों से परिपूर्ण की विनती सूर्यदेव से करते हुए संख्या के अनुसार मंत्र उच्चारण पाठ को पूरा 108 बार श्रवण करें। सूर्यदेव आपको शत्रुओं से मुक्त करके आपके जीवन में नई ऊर्जा का प्रवाह करना शीघ्र प्रारंभ कर देंगे, क्योंकि ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी मंत्र है। भक्तों, सच्ची श्रद्धा भाव से पूरा जरूर श्रवण करें। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च।
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितौ सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च।
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोषान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च।
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात् उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगादोदितं मामकं वचः यथाहं शत्रुहोसान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषाभे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च।
ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। ॐ अश्वध्वजाय विद्महे पाशहस्ताय धीमहि तन्नः सूर्यः प्रचोदयात्। उदितो सूर्यो अगाधोदितं मामकं वचः यथाहं शत्रुः सान्यः सप्तनः सप्तनः सप्तनक्षयणो वृषावे राष्ट्रो विशसैः यथा हवेषां वीराणां विराजानि जनस्य च। अगर आप इस वीडियो से संतुष्ट हैं और आपको ये वीडियो लाभप्रद लगा हो तो वीडियो को लाइक करें, दोस्तों को शेयर करें और चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजा दें भक्तों, ताकि आपके जीवन को खुशहाल बनाने वाली नोटिफिकेशन सबसे पहले आप तक पहुंचे। धैर्य रखें और सही कर्म करते हुए सूर्यदेव पर भरोसा रखें और जब भी मौका मिले चिंता से मुक्त होकर मंत्र उच्चारण पाठ को पूरा जरूर सुनें। आपकी सभी मनोकामनाओं की पूर्ति शीघ्र होगी भक्तों।